नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अफ्गान राष्ट्रे जीवनरक्ष औषधानि वैक्सीन औषधानि इतरमानुषिक साहाय्यं च आचर्य भारत सर्वकारः अफ्गान राष्ट्रं विरुद्ध्य पाकिस्तान राष्ट्रेण कृते बॉम्ब आक्रमणे 9 बालकाः एका नारी च अभिभाव्य 10 जनाः मृताः सन्ति। 370 टन् जीवन औषधानि तत्कालीनरीत्या भारतराष्ट्रेण प्रेषितानि सन्ति। अस्मिन् वर्षे अफ्गान राष्ट्रं प्रति प्रेषयन्तं तृतीयं साहाय्यं भवत्येतत्। प्रमुख भारत अफ्गान स्वास्थ्य संघः मिथः $100 मिलियन मूल्ययुक्तम् औषध व्यापारस्य हस्ताक्षरं कृतवन्तौ स्तः। तालिबान मन्त्रिणः नूरुद्दीन असीसी महोदयस्य भारत राष्ट्रसन्दर्शनात् परमेव एषः निर्णयः समजायत। परिशुद्ध सऊदी अरेबिया राष्ट्रे मक्का मदीना इति परिशुद्ध देवालय सन्दर्शनार्थम् आगतानां तीर्थाटकानां संख्यायां बृहती वर्धना एव सञ्जाता इति सऊदी हज् उम्रा मन्त्रालयः अभिप्रैति स्म। जुमादुल अव्वल मासेषु राष्ट्रात् बहिः 1,07,00,000 तीर्थाटकाः राष्ट्राभ्यन्तरात् 1,30,00,000 तीर्थाटकाश्च उम्रा इति विशुद्ध आचरणार्थम् आगताः सन्ति। धन्यवादः।